मन्दे पद्मकरा प्रसन्नवदना सौभाग्यदाम् भाग्यदा हस्ताभ्याम् अभयप्रदा मणिगणेर्नानाविधैर्भूषिता भक्ताभीश्च हरिहर ब्रह्मादिभिः सेविता पार्श्वे पङ्कज शङ्खपद्मनिधिभिः युक्ता सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवनतमाशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् प्रकृतिम् विकृतिम् विद्याम् सर्वभूतजितप्रदाम् श्रद्धाम् विभूतिम् सुरभिम् नमामि परमात्मिका वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मी नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणी नमामि कमलां काता कामाक्षी क्रोधसम्भवा अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभा अशोकां अमृतां दीप्तां लोकशोकविनाशिनी नमामि धर्मनिलयामि करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रिया प्रसन्ना प्रसादाभिमुखीं प्रभा नमामि चन्द्र चन्द्राम् चंद्रा चन्द्रा चन्द्र सगोदरी शतुर्भुजां चन्द्ररूपाम् इन्दिराम् इन्दुशीतला पाकार पुष्टिम् शिवां शिवकरीं सती विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्ता शुक्रभाल्यां वरां श्रियं भास्करीं बिल्लनिलयां वरारोहां यजस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममारि धन धान्यकरीं सिद्धिम् स्त्रैरसौम्याशुभप्रदा नृपवेश्म गतानन्दाम् वरलक्ष्मीं वसुप्रदा शुभाराम् हिरण्यप्राकाराम् समुद्रतनया लक्ष्मी मङ्गला दारिद्रध्वंसिनी देवी सर्वापद्रववारिणी नवदुर्गा महाकाली ब्रह्मविनमशिव्याल श्रीमरेश्वरस्ति महालक्ष्मी क्षीरसमुद्रराजतनयाम् श्रीरङ्गधा देव वनिता लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्ध ब्रह्मेन्द्र गङ्गाधरा त्वां त्रैलोक्युटुम्बे